का कर्मणः फलं भवति अस्माकम् इति चेत् यदा कर्तुः एते गुणाः कर्तुः यदा भवन्ति तदैव कर्मणः फलम् उपलभ्यते, अन्यथा न उपलभ्यते। कर्तृवैगुण्यमित्युच्यते अन्यथा। अतः के ते गुणाः इति अत्र अष्टौ एते हि आत्मगुणाः स्मृताः। दया, क्षमा, अनसूया अनसूया, शौचम्, अनायासम्, अनायासमङ्गलम्, अनायासः अथवा मङ्गलम्, अकार्पण्यम्, अस्पृहम्, एते आत्मगुणाः। अष्टौ आत्मगुणाः यत्किञ्चित् कर्म क्रियते, उत्थाय यदि कर्म क्रियते तदनन्तरं कर्म सम्पूर्णतया कृतमस्ति, परन्तु वारं वारम् उच्यते हे मम अतीव आयासः भवति इति। यद् दैवं कर्म क्रियते तस्मिन् प्रसङ्गे यः आयासः भवति अस्माकं तदुद्दिश्य पुनः आयासः भवति भवति इति न वक्तव्यम्। एवञ्च किं भवति तेन कर्मणा यत् पुण्यम् उपलभ्यते तत् पुण्यं नश्यति। यद्यपि यज्ञादिकं कर्म यद्यद्वर्तते तत्सर्वमपि कष्टमेव। यदि यज्ञः समाचर्यते तत्र धूमराशिः कदाचित् भवेदेव, भवति कष्टं भवति, अतीव कष्टम् अनुभूय मया कृतं, किमर्थं कृतं? तव उद्धारार्थं कृतं किल। तत्र पुनः अत्यन्तं कष्टमनुभूतम् इति न वक्तव्यम्। कष्टं भवत्येव। तत्त्वम्। अतः भगवत्कर्मणः समाचरणे आयासः भवति। मङ्गलं नाम किम्? मङ्गलवस्तूनां धारणम् इत्यर्थः। वा अथवा तुलसीमालां वा इत्यादिरूपेण तत्तत्काले यन्मङ्गलं वस्तु भवति तस्य धारणं भवेत् इति मङ्गलं नाम मङ्गलधारणम् इत्यर्थः। अकृपणत्वम्, एवम् अत्याशाभावः, कृपणता कुत्रापि न भवेत्। यदि कृपणत्वं भवति तर्हि तेन साकं सम्भाषणमपि न कर्तव्यम् इति शास्त्रम्। कृपणः भवति चेत् तेन साकम् अस्माकं सम्बन्धः कदापि न भवेत्। अत्यन्तं कृपणः किल सः, यत्किमपि सः अपकारं कर्तुं समर्थो भवति सः कृपणत्वादेव। अतः अत्याश्चर्यं मम एतद्वाक्यं श्रुतं मया। अत्यन्तं वाक्यं। गुरोर्नाम न गृह्णीयात्, गुरोर्नाम न गृह्ण्यात् शिष्यः भार्या पतेरपि इति वर्तते। गुरूणां प्रत्यक्षरूपेण नामग्रहणं न करणीयम्, अस्माकं गुरवः इति वक्तव्यम्। तदैव भार्या पतेः अपि नाम न स्वीकरोति। एवम् उत्तरतः किमुच्यते, न कृपणस्य इति वदति। कृपणस्य नामापि अस्माभिः नैव स्वीकर्तव्यम् इति उच्यते। अर्थात् कृपणस्य सम्पर्कः कदापि नैव करणीयः। सः यत्किमपि कर्तुं शक्नोति, दुष्टः इति न। मित्रस्य यदि प्राणगमनप्रसङ्गः भवति
तदानीं तं स्वीकृत्य चिकित्सालयं प्रति गत्वा तत्र तस्य तत् समीकरणं कर्तुं शक्यते। परन्तु अयं चिन्तयति यदि अहम् एनं नेष्यामि तर्हि तत्र धनं को वा दास्यति, अनन्तरं मम धनम् आगच्छति वा न वा इत्यालोच्य सः किं करोति, मृतप्रायं सन्निहित मृत्युमपि मित्रं तत्रैव त्यक्त्वा गच्छति। अतः कृपणानां कृते अत्यन्तं कठिनतया उच्यते, अकृपणत्वम् आवश्यकम्, अत्याशापि नैव करणीया इति उक्तम्। दयाद्यष्टगुणानां प्रागुक्तमेव हि लक्षणम् गर्भाधानादिसंस्कारस्वरूपं वक्ष्यते क्रमात्। दयादि अष्टगुणानां प्रागुक्तमेव हि लक्षणम्। दया इत्यादि, दया नाम का, क्षमा नाम का, अनसूया नाम का, अनसूया नाम एवम् ईर्ष्या, ईर्ष्या नाम किम् इति चेत् परोत्कर्ष असहिष्णुत्वम्, तथा असूया भवति। यल्लक्षणं वर्तते तत्पूर्वमेव अस्माभिः प्रतिपादितं वर्तते, अतः अत्र न वितन्यते, विस्ताररूपेण न कथ्यते इति उच्यते। गर्भाधानादि संस्कारस्वरूपं वक्ष्यते क्रमात्। इदानीं षोडश संस्काराः इति उक्ताः, तत्र गर्भाधानम् इति प्रथमतः वर्तते। अतः तस्य स्वरूपं किम् इति ब्रह्मदायुज्यम् इति शङ्कोऽब्रवीत् मुनिः। शङ्कः लिखितः इति प्रसिद्धम् अत्यन्तं ऋषिद्वयम्। स्मृतिकारः शङ्कः, लिखितोऽपि स्मृतिकारः। अतः शङ्कः वदति गर्भाधानम् इति यः संस्कारः वर्तते साष्टं कृत्वा संस्कारं विधाय उत्तरतर ब्रह्म सायुज्यं सः प्राप्नोति। अर्थात् ब्रह्मलोके ब्रह्मणा सह अयमपि मोदते, पुनः तस्मात् स्थानात् च्युतो न भवति इति उच्यते। लभते ब्रह्म सायुज्यम् इति शङ्को अब्रवीन्मुनिः। संस्कारैः संस्कृतः पूर्वैः उत्तरैरपि च संस्कृतः नित्यम् अष्टगुणैर्युक्तो ब्राह्मणो ब्रह्मलौकिकम् ब्राह्मं पदम् अवाप्नोति यस्मान् नच्यवते पुनः इति उक्तम्। ब्राह्मणस्थानम् इत्यस्य अर्थः कः? यः संस्कारैः संस्कृतः पूर्वैः उत्तरैरपि संस्कृतः, अर्थात् पूर्वं ये संस्काराः तैः संस्कारैः, उत्तरत्र ये संस्काराः कथ्यन्ते तैः संस्कारैः सर्वदा आत्मगुणैश्च युक्तः कश्चन ब्राह्मणः यदि सम्यगेव संस्कारादीन् करोति तर्हि ब्रह्मलोके ब्रह्मस्थानं प्राप्नोति इति नार्थः। ब्रह्मलोके ब्रह्मणा सह मोदते, तत्रैव स्थित्वा तदनुग्रहेण सुखं प्राप्नोति, तस्मात् स्थानात् नच्यवते, पुनः अस्माकं लोकं प्रति नैव आगच्छति इति उच्यते। ब्राह्मं पदम् अवाप्नोति यस्मात् नच्यवते पुनः। संस्कारश्च द्विधा। अयं संस्कारः यः उक्तः स तु संस्कारः द्विधा वर्तते। ब्राह्मणः दैवः इति संस्कारस्य द्वैविध्यम्, अर्थात् ब्राह्मसंस्कारः दैवसंस्कारः इति। तत्र गर्भाधानादिकं तत्र स्मार्तो ब्रह्म इति स्मृतः। स्मृत्युक्तः गर्भाधानसंस्कारः यः वर्तते स तु संस्कारः ब्राह्मसंस्कारः इत्युच्यते। पाकयज्ञादिकं कर्म दैव इत्युच्यते बुधैः। पाकयज्ञम् इति वर्तते, तादृश यत् कर्म वर्तते दैवसंस्कारः इति पण्डितैः परिगणितः। ब्राह्मणेन संस्कृतस्तावत् ऋषिसायुज्यमाप्नुयात् लभते देवसायुज्यम्। अतः ब्राह्मसंस्काराः इति ये उक्ताः तादृशसंस्कारैः संस्कृतः सर्वदा यः संस्कृतौ ब्राह्मणः वर्तते सः पुनः
ऋषि सायुज्यं प्राप्नोति एवं दैव संस्कारैः संस्कृतः पुरुषः पुनः देव सायुज्यं प्राप्नोति इति उक्तम्। तत् कुतः इति अस्माकमेव ज्ञानं भवति उत्तरत्र, अतः एतदुक्तम् अत्र परिभाषारूपेण उक्तम्। अत्र परिभाषा समाप्ता इदानीम्। अत्र श्रावणी सर्पबलिः चैत्री होलाक्यं कर्म आश्वयुजी पुण्ड्रोद्देश्य कर्म विशेषः। 40 संस्काराः उक्ताः। तेषु उक्तेषु मध्ये 7 पाकयज्ञाः इति वर्तन्ते। 7 वर्तन्ते पाकयज्ञाः। तत्र श्रावणी इति वर्तते। तत्र श्रावणी इत्यस्य नाम किम् इति चेत् श्रावणी इति सर्पबलिः उच्यते। सर्पान् उद्दिश्य बलिं यत् दद्मः बलिकर्म वर्तते, अतः कर्णाटकप्रदेशे बहु क्रियते तत्। तादृश बलिं कर्म यद्वर्तते बलिकर्म तदेव श्रावणी इति उच्यते। चैत्री इत्यपि वर्तते किञ्चित् पाकयज्ञः, कश्चन पाकयज्ञः। होला होला इति वर्तते। होला इति यत् कर्म वर्तते तदेव कर्म चैत्री इत्युच्यते। आश्वयुजी इति वर्तते। पुण्ड्रोद्देशकं यत् कर्म विषये यत् कर्म वर्तते तत् आश्वयुजी इति वर्तते। एतत् सर्वं किं तत्तन्मासे क्रियते, अतः तन्मासेन मासनाम्ना एतेषां विशेषरूपेण उल्लेखः क्रियते। पुनः इदानीम् उच्यते संस्कारविषये श्रुतिः वर्तते। एते संस्काराः अस्माभिः कर्तव्याः इत्यस्मिन् विषये किं प्रमाणम् इति चेत् ब्राह्मेण संस्कारेण संस्कृतः ऋषीणां समानतां सायुज्यं गच्छति, दैवेन संस्कारेण संस्कृतो देवानां समानतां सायुज्यं गच्छति इति अस्माभिः यदुक्तं तद्विषये श्रुतिः। यद्यपि सर्वदा एवमेव उच्यते, यद्यत् सम्प्रदायरूपेण यत् कर्म आगतमस्ति तस्मिन् विषये श्रुतिः भवत्येव इति। यतः अनन्ता वै वेदाः इत्युच्यन्ते। वेदानाम् आनन्त्यं वर्तते। इदानीं यद् उपलभ्यते तावदेव न, वेदानाम् आनन्त्यम्। अतः शाखाः बह्व्यः शाखाः सन्ति किल। इदानीं सर्वाः शाखाः लुप्ताः। कदाचित् एकं वा शाखाद्वयं वा इदानीम् अवशिष्टम्, अन्यत् सर्वं नष्टमस्ति। अतः तत्र तत्र सर्वम् अपि उक्तं वर्तते। आत्माष्टगुणहीनस्य लोको यः परिकीर्तितः ऋषिभिर्निन्दितोऽसौ तस्मादष्टगुणं व्रजेत् इति। आत्मा अष्टगुणहीनस्य लोकः परिकीर्तितः इति तावदेव उक्तम् अत्र। उत्तरत्र अस्माभिः योज्यं भवति। अष्टगुणहीनस्य लोकः यः परिकीर्तितः, आत्माष्टगुणहीनस्य यः लोकः परिकीर्तितः, अष्टगुणहीनो यः भवति कर्ता सः अन्यत् लोकं गच्छति। एतत् कुतः उच्यते इति चेत् पूर्वं किम् उक्तम्, ब्राह्मं लोकं प्राप्नोति, दैवसायुज्यं प्राप्नोति इत्यादि सर्वम् उक्तम्। तत् कस्य इति विचारे यः संस्कारैः संस्कृतः आत्म अष्टगुणयुक्तो भवति तस्यैव तादृशसायुज्यम् उक्तम्। यदि एते अष्टगुणाः न सन्ति चेत् किं भवति इति चेत् अष्टगुणहीनस्य लोकः यः परिकीर्तितः ऋषिभिः निन्दितः असौ इति अस्माभिः ज्ञातव्यम्। निन्दितं लोकं प्रति सः गच्छति इत्यर्थः। तस्मात् अष्टगुणं व्रजेत्। अतः अष्टगुणस्य स्वीकारे अस्माभिः यत्नः करणीयः। आत्माष्टगुणसम्पन्नः संस्कारैरपि संस्कृतः लभते ब्रह्मसायुज्यम् इति वेदस्य निर्णयः अथवा शास्त्रनिर्णयः इति पुनः उच्यते। अतः कथमपि यः कर्ता भवति कर्तरि पुनः उत्तमगुणाः आवश्यकाः भवन्ति। गुणहीनः आडम्बररूपेण अर्थात्
ಬಾಹ್ಯಲೋಕಂ ಪ್ರತಿ ಪ್ರದರ್ಶಯಿತು ಯತ್ಕರ್ಮ ಕ್ರಿಯತೆ ತೇನ ಕರ್ಮಣ ಕಿಂಚಿದಪಿ ಫಲಂ ನ ಭವತಿ. ಮೂಲತಃ ಅರ್ಥಾತ್ ಆತ್ಮನಃ ಆತ್ಮಾ ಪುನಃ ಪ್ರಥಮತಃ ಅಷ್ಟಗುಣಾನ್ ಆಧಾತುಂ ಕಿಂಚಿತ್ ಕಿಂಚಿದಿವ ಪೂರ್ಣರೂಪೇಣ ತತ್ಸರ್ವೇ ಗುಣಾಃ ನೈವ ಅಸ್ಮದ್ವಶಾಃ ಭವಂತಿ किन्तु किंचित किंचित रूपेण अपि तेषां गुणानां स्वायत्तीकरणे यत्नः कर्तव्यम् इत्यर्थः. अतएव गौतमः वदति यस्येते 40 संस्काराः न च 8 आत्मगुणाः न सः ब्रह्मणः सायुज्यं सालोक्यं गच्छति इति उच्यते. यस्य एते 40 संस्काराः 40 संस्काराः न वर्तन्ते एवं 8 आत्मगुणाः अपि न सन्ति एवं चेत् सः ब्रह्मणः सायुज्यं सालोक्यं सः न गच्छति. अतः सः ब्रह्म सायुज्यं वा ब्रह्म सालोक्यं वा न गच्छति. ब्रह्म सायुज्यं ब्रह्म सालोक्यं नाम किम्? अस्माकं मते किं भवति? मोक्षे 4 भेदाः भवन्ति. सायुज्यं सालोक्यं सारूप्यं सामीप्यम् इति भवति. सालोक्यं नाम सर्वदा भगवद्दर्शनं कुर्वन्ति इत्यर्थः. सालोक्यम्. एवं सायुज्यं नाम ब्रह्मणि एव स्थित्वा तदन्तर्गत्वा भोगान् सः भुञ्जते. कैवल्यं नाम मोक्षः तदुच्यते. अतः ब्रह्म सालोक्यमपि अर्थात् सर्वदा ब्रह्मणः दर्शनमपि न भवति, ब्रह्मणा साकम् उपस्थितिरपि न भवति इति अत्र उक्तम्. नैव तथा नास्ति. यः अष्टगुणहीनो भवति तस्य ब्रह्मणा साकम् अवस्थितिरपि न भवति, ब्रह्म दर्शनमपि भवति, भोगोऽपि न भवति, जायते तदपि न भवति. गर्भाधानं समारभ्य च उपनीत्यन्तमेव हि सर्वेश इदानीम् उच्यते. पश्यतु, सर्वेषामपि संस्काराः नियताः इति निश्चिताः. गर्भाधानमारभ्य उपनयनपर्यन्तं ये संस्काराः अस्माभिरुक्ताः ते संस्काराः पुनः सर्वेषां नियतसंस्काराः इत्युच्यन्ते. अनन्तरं स्नातकाद्या हि संस्काराः सर्वेषां नियता न वै. स्नातकत्वं वर्तते, तदारभ्य ये संस्काराः अत्र लिखिताः सन्ति ते पुनः सर्वेषां नियतसंस्काराः इति न. यदि नियतौ स्नातकादीनां विरोधः स्यात् स्नातकादीनां संस्काराणां नियतसंस्काराः इति यदि उच्यन्ते तर्हि श्रुतिविरोधः भवति. अतः तथा न वक्तव्यम् इति उक्तम्. यदि च इतरता ब्रह्मचर्यादेव प्रवृजेत् गृह इति एतत् कुतः उच्यते? ब्राह्मणानामेव एते संस्काराः कथिताः इति. तत्रापि अयं विचारः क्रियते. गर्भाधानमारभ्य उपनयनपर्यन्तं संस्कारः कथितः प्रतिपादितः स तु संस्कारः नियतः इति. उपनयनानन्तरं कः वर्तते संस्कारः? समावर्तनं विवाहः इति वर्तते. विवाहकरणं ब्रह्मचारिणाम् आवश्यकम् इति नास्ति नियमः. ब्रह्मचारिरूपेणैव स्थित्वा सः गृही न भवति, वनी न भवति, साक्षात् सन्यासं स्वीकर्तुं सः शक्नोति. तदेव उच्यते. अतः यदि च इतरता ब्रह्मचर्यादेव प्रवृजेत् साक्षात् ब्रह्मचर्याश्रमानन्तरं सः सन्यासाश्रमं प्रति गच्छेत्. गृहाद्वा वनाद्वा अथवा ब्रह्मचारी भूत्वा गृही भूत्वा वनी भूत्वा प्रव्रजेत् इत्यपि श्रुतिः वर्तते. एवञ्च किमुक्तं स्यात्? ब्रह्मचर्यादेव यदि सन्यासं प्रति गच्छति तर्हि उपनयनसंस्कारानन्तरं विवाहसंस्कारः नियतः इति यदि उच्यते चेत्
कथं वा सः गृही न भवेत्, गृही अभूत्वा कथं वा सन्यासं प्रति सः गच्छेत् इति भवति। अतः उपनयनपर्यन्तं संस्काराः ये कथिताः नियताः, अनन्तरं विवाहकरणं तदिच्छा। वनं प्रति गमनं कलियुगे वानप्रस्थ संस्कारः वानप्रस्थाश्रमः निषिद्धः, कलियुगे नास्ति इति उच्यते। अतः तत्सर्वं करणीयमेव इति न नियतिर्वर्तते। तदेव उच्यते यदि च इतरता ब्रह्मचर्यादेव प्रवृजेत् गृहाद्वा वनाद्वा इति। सन्यासं स्वीकृत्य ब्रह्मनिष्ठो भवेत्, अहं ब्रह्मनिष्ठो भवामि इति यदि अभिलाषः भवति तर्हि ब्रह्मचर्यं समाप्य गृहस्थाश्रमम् अस्वीकृत्य साक्षात् सन्यासी भवितुमर्हति। अथवा गृहस्थाश्रमं स्वीकृत्य अनन्तरमपि सन्यासं स्वीकर्तुं शक्यते। अथवा वानप्रस्थाश्रमात् गृही भूत्वा वनी भूत्वा वानप्रस्थाश्रमं प्रविश्य तदनन्तरमपि सन्यासं स्वीकर्तुं शक्यते इति उक्तम्। अतः स्नातकादि यानि व्रतानि उक्तानि तानि नैव नियतानि, अवश्यं सर्वैः अनुष्ठेयानि इति नास्ति नियमः। एते इदानीम् उच्यते, पश्यतु। एते निरुक्ताः संस्काराः द्विजानाम् एव हि संस्मृताः। एते संस्काराः केषां? द्विजानाम् एव हि एते संस्काराः संस्कृताः। द्विजानाम् इत्यस्य अर्थः कः? द्वौवारं जायते द्विवारं जायते यः सः द्विजो भवति। एवञ्च ब्राह्मणस्य क्षत्रियस्य वैश्यस्य च एते संस्काराः निरूपिताः। न केवलं शूद्रस्य एते संस्काराः न भवन्ति, उपनयन संस्काराः न भवति। अतः तदेव उच्यते। चत्वारिंशत् संस्काराः अपि ब्राह्मणक्षत्रियवैश्यानां कृते विशेषरूपेण ये द्विजाः सन्ति तेषामेव इति ज्ञातव्यम्। अत्र याज्ञवल्क्यः वदति ब्रह्मक्षत्रियविट् शूद्रावर्णास्त्वाद्याः त्रयः द्विजाः। तेषु चतुर्वर्णेषु मध्ये आद्याः त्रयः युक्ताः त्रयः द्विजाः इति उच्यन्ते। निषेकादिश्मशानान्ताः तेषां वै मन्त्रदक्रिया। गर्भाधानादि संस्कारम् आरभ्य पुनः श्मशानपर्यन्तमपि तेषां द्विजातीनां पुनः मन्त्रतः क्रियाः भवन्ति। शूद्राणां पुनः विवाहोऽपि भवति। एवं केचन अन्ये संस्काराः भवन्ति, परन्तु मन्त्रतः न, तन्त्रतः भवन्ति। सूक्तादीनां पठनेन, तत्र केवलं स्तोत्रादीनां पठनेन तत्र विवाहादिकार्यं करणीयं भवति। तत्र वेदमन्त्राणाम् उपयोगः न भवेत् इत्यर्थः। उपयुज्य तत्र यज्ञादिकं विधाय यथा ब्राह्मणानां कृते विवाहः क्रियते तथा न करणीयम् इति उच्यते। तदेव उच्यते उत्तरत्र अमन्त्रकन्तु संस्कारां शूद्राणाम् अब्रवीत् यमः। यमः इति कश्चन स्मृतिकारः, सः वदति, यमः नाम सः यमः न, स्मृतिकारः यमः वदति मन्त्राभावेन अमन्त्रकन्तु संस्कारं शूद्राणामपि वर्तते। एवञ्च संस्काराः एव न सन्ति इति नार्थः, किन्तु संस्कारस्तु करणीयः, परन्तु तत्र मन्त्राणाम् उपयोगः न भवेत् इति उच्यते। विना मन्त्रेण संस्कृतः एतस्य चूडाकरणान्त अभिप्रायम् अत एव आपस्तम्भः। शूद्राणां कियत्पर्यन्तम् एतत् करणीयम्? यदि कश्चन शूद्रः पुत्रः सञ्जातः तदानीं किं करणीयम् इति चेत् शूद्रादीनपि तत्र चौलसंस्कारपर्यन्तम्
अमन्त्रकेण रूपेण संस्काराः विधेयाः इत्यर्थः। तदनन्तरं चौलानन्तरम् उपनयनम् इति वर्तते। उपनयनसंस्कारः समन्त्रकं वा अमन्त्रकं वा उपनयनसंस्कारः शूद्रादीनां न भवति इति उच्यते। तदे अशूद्राणाम् उपनयनं वेदाध्ययनम् अज्ञाधेयं फलवन्तरूपिणी इति शूद्राणाम् उपनयनादेः निषेधात् इति भावः। अतः तेषाम् उपनयनस्य निषेधो वर्तते। वेदाध्ययनम् इति वर्तते, अज्ञाधेयम् इति वर्तते। यदि उपनयनसंस्कार एव न भवन्ति तर्हि तदनन्तरं वेदाध्ययनं न भवति। अज्ञाधेयः इति वर्तते। अज्ञाधेयः प्रतिदिनं ब्रह्मचारी यः वर्तते सः अग्निकर्म करोति, तत्सर्वं न भवति। एवम् एतेषां कर्मणाम् अभावः तेषाम्। एतानि कर्माणि पुनः अत्यन्तं फलवन्ति च इत्यपि उक्तम्। अज्ञादेयं फलवन्ति च कर्माणि। एतत् कुतः उच्यते इति चेत् अशूद्राणाम् उपनयनं वेदाध्ययनम् अज्ञादेयम् इत्यादि कर्माणि न भवन्ति, विजातीनां भवन्ति किल, भवन्ति। किमपि फलं नोपलभ्यते वा? जिजातिभिराचर्यते, किं फलं नोपलभ्यते वा इति चेत् नैव फलवन्ति च कर्माणि। अतः ब्राह्मणैः जिजातिभिः अवश्यम् एतत् सर्वं करणीयं। करणे पुनः फलमुपलभ्यते। एतत् अत्र प्रदर्शितं कुतः इति चेत् मीमांसकानां मतं वर्तते। ते तु वदन्ति सन्ध्यावन्दनादिकं यत् नित्यं कर्म वर्तते, ब्रह्मचारिणां कर्म यत् वर्तते तद् नित्यं कर्म इत्युच्यते। तस्य अकरणे प्रत्यवायः भवति, करणे पुनः फलं नोपलभ्यते इति मीमांसकानां केवलं मतम्। अस्माकं वैदिकानां तथा मतं न। अस्माभिरुच्यते फलवन्ति च कर्माणि। एतानि कर्माणि फलवन्ति, फलम् अवश्यम्। एतानि कर्माणि अवश्यं यच्छन्ति। अतः फलवन्ति च एतानि कर्माणि। तैः यथा उच्यते अकरणे प्रत्ययः, करणे किमपि नास्ति, तथा नास्ति। प्रतिदिनं यदि सन्ध्यावन्दनं क्रियते तर्हि अवश्यं फलम् उपलभ्यते एव। यतः प्रयोजनं विना न मन्दोऽपि प्रवर्तते इति वर्तते। एवञ्च प्रयोजनमेव नास्ति, अकरणे प्रत्यवायः भवति इति कथं वा वक्तुं शक्यते इति शूद्राणाम् उपनयनादेर्निषेधात् इति भावः। अतः शूद्रादीनां प्रति उपनयनादिः यद्यपि नास्ति। ब्राह्मपुराणे तु शूद्रस्य विवाहेतर सकलसंस्कारनिषेधः दर्शितः। शूद्रस्य विवाहः वर्तते वा न वा? वर्तते। तदितरसंस्काराः ये सन्ति तेषां निषेधः ब्राह्मपुराणे दर्शितः। विवाहमात्रसंस्कारं शूद्रोऽपि लभतां सदा इति वर्तते। तस्यापि विवाहसंस्कारः वर्तते, अन्यथा किं भवति? विवाहसंस्कारभागे लोके अव्यवस्था भवति। यः कोऽपि पुरुषः यां काञ्चित् स्त्रियं स्वीकृत्य उपभोगं करोति, अतः तस्य संस्कारः भवेत् विवाहः इति। यदि शूद्राणामपि विवाहाख्यः संस्कारो न भवति तर्हि समाजे अव्यवस्था आगच्छति। अतः तेषां विवाहसंस्कारः वर्तते एव इति उच्यते। अतो विहित प्रतिषिद्धत्वात् विकल्पो वेदितव्यः। एवञ्च शूद्राणां कृते कदाचित् क्वचित् चूडाकरणान्तसंस्कारः वर्तते इति एकस्यां स्मृतौ उक्तम्। परम् अन्यस्मिन् प्रमाणे किमुक्तम्? विवाहेतर संस्कारः न वर्तते इत्यपि उक्तम्।
एवं क्रमेण चूडापर्यन्तं संस्कारः वर्तते इति एकत्र विवाहं विहा अन्यः संस्कारः नास्ति इति अपरत्र प्रमाणे उक्तम् एवञ्च ये एतादृश प्रतिषेधः यत्र अस्माकम् उपलभ्यते तदानीं किं करणीयम् इति चेत् तत्र विकल्पः समाश्रयणीयः विविधप्रसिद्धित्वात् विकल्पो वेदितव्यः अतः विकल्पः यदि इच्छा वर्तते तर्हि करोतु नास्ति तर्हि न करोतु विहीनः अमन्त्रकः विवाह संस्कारः अवश्यं विधेयः इति उच्यते द्विजानामेव मन्त्रसंस्कार इत्याह मनुरपि एवं द्विजातीनाम् एव पुनः मन्त्रैः संस्कारः करणीयः इत्युक्तवान् वैदिकैः कर्मभिः पुण्यैः निषेकादिर्द्विजन्मनां कार्यशरीरसंस्कारः पावनः प्रेत्य च इह च तदेव उच्यते इहलोके मरणानन्तरं परलोकेऽपि पावित्र्यम् उत्पादयति कर्म संस्काराः पावित्र्यम् उत्पादयन्ति अतः ब्राह्मणादित्रैवर्णिकानां वेदोक्तमन्त्रैः एव संस्काराः विधेयाः इति मनुरपि ब्राह्मणादित्रिवर्णानां कृते मन्त्रसंस्कारः मनुना कथितः वैदिकमन्त्रसाध्यत्वेन कर्मणां वैदिकत्वं पावनत्वं च द्विविधदोषप्रशमनद्वारेण तदाह मनुः कर्मणां वैदिकत्वम् इति कुतः उच्यते वैदिककर्म इदं कर्म वैदिकम् इति कुतः उच्यते चेत् वेदोक्तमन्त्रपुरस्सरम् एतत् अतः वैदिकं कर्म इति उच्यते अपि च यदा मन्त्राणाम् उपयोगः क्रियते तदानीं तत्कर्मणां पावनत्वमपि सिद्ध्यति अतः वैदिकत्वं पावनत्वं च वैदिकमन्त्रसाध्यम् किञ्चित् जलं स्वीकुर्मः वयं कलशमध्ये जलं स्थापयामः अनन्तरं किं कुर्मः कलशं स्पृष्ट्वा अस्माभिः मन्त्राणां पठनं क्रियते इदानीं मन्त्रेण इदं जलं पूतम् इत्युच्यते पवित्रीकृतम् इति अनन्तरं तस्य जलस्य प्रोक्षणं क्रियते साक्षात् एकस्मिन् कलशे जलं निक्षिप्य पुनः तत् स्वीकृत्य सर्वेषाम् उपरि प्रोक्षणं न क्रियते कुतः न क्रियते तज्जलं तदानीं मन्त्रैः नैव पूतं नैव पवित्रीकृतम् अतः मन्त्रैः पावनत्वम् आधातुं शक्यते अतः मन्त्रपूतं वदे मन्त्रपूतं जलं भवेत् मन्त्रपूतां वदेत् वाणीम् इति वर्तते वैदिकमन्त्रसाध्यत्वेन कर्मणां वैदिकत्वमपि आगच्छति पावनत्वमपि एवञ्च द्विविधदोषप्रशमनद्वारेण तदेव उच्यते उभयविधदोषाणामपि तत्र गर्भाधाने संस्काराः वैदिकमन्त्रसाध्याः संस्काराः वैदिककर्माणि इति मनुस्मृतोऽपि पूर्वमपि उक्तम् उत्तरत्रापि एतत् सर्वम् उच्यन्ते तत्र द्विविधदोषाणां परिहारः भवति वैदिकमन्त्राणां प्रयोगेन अतः तस्य कर्मणः पावनत्वम् इत्यपि पवित्रं किं भवति पावनं किं भवति यत् दोषं परिहरति तत् पावनम् अतः मन्त्रपूतं यत् जलं वर्तते तस्य प्रोक्षणेन यश्च दोषः आसीत् स तु दोषः अपगच्छति अत एव मन्त्रपूतस्य जलस्य पावनत्वम् इति अङ्गीक्रियते अन्यथा पावनत्वं नास्ति एवञ्च गर्भाधानकर्मणि एव गार्भैः होमैर्जातकर्ण चूडा मौञ्जी निबन्धनैः वैदिकं गार्भिकं चैनं द्विजानाम् अपमृज्यते इति उच्यते अतः तत्र द्विविधदोषः भवति
वैदिकम् इति भवति, गार्भिकम् इति भवति, गार्भः तादृशदोषद्वयं परिहरति वैदिकं कर्म। गर्भाधानसंस्कारेण किं भवति इति चेत् वैदिकं तदेव उच्यते। गर्भशुद्धिकारक होमाः क्रियन्ते। एवं जातकर्म चौल उपनयन इत्यादि संदर्भेषु इत्यादि प्रसंगेषु पुनः यः गर्भशुद्धिः बीजशुद्धिकारक होमैः द्विजातीनां पुनः गर्भस्य बीजमूलकस्य दोषस्य च परिहारो भवति इति मनुः एव पूर्वम् अब्रवीत् इत्युच्यते। बीजदोषः इत्यस्य अर्थः कः? बीजदोषस्य अर्थः बीजं शुक्रशोणितं वैजं वैजिकम् इत्युक्तं किल, बीजात् उत्पन्नं वैजिकं बीजदोषः वैजिकं बीजं बीजदोषः इत्यस्य अर्थः कः? शुक्रशोणितदोषः। एवञ्च शुक्रशोणितं तद्दोषजनितं वैजिकं भवति। अतः तादृशदोषस्य परिमार्जनार्थं तत्र गर्भाधानसंस्कारः क्रियते। अशुचिः गर्भनिवासजनितं गार्भिकं। गार्भिकं दोषः नाम कः? गार्भिकः दोषः गर्भे निवसति अयं शिशुः। एवञ्च गर्भमध्ये यदा शिशुः निवसति गर्भस्थानम् इति यद्वर्तते तत्स्थानम् अशुचिस्थानम्। एवञ्च अशुचिस्थाने वासं विहाय शिशोः दोषः समुत्पद्यते। स तु दोषः गार्भिकः दोषः इत्युच्यते। तस्य दोषस्य परिहारार्थं गर्भाधानसंस्कारः क्रियते। एवञ्च होमः इत्याख्य संस्काराभावे गर्भाधानादि संस्काराः यदि क्रियन्ते तर्हि एतेषां दोषाणां परिहारः न भवति। अतः गर्भाधानसंस्कारेण किं प्रयोजनम् इति यदि यः कोऽपि पृच्छति तर्हि गार्भिकं वैदिकम् इति दोषद्वयस्य परिमार्जनार्थं गर्भाधानसंस्कारः क्रियते इति उच्यते। तत्र वैदिकमन्त्राणां प्रयोगः क्रियते, होमः क्रियते। तेन होमेन च दोषद्वयस्य परिमार्जनम् इत्युच्यते। शूराकरणान्तकर्मा विदाय आह याज्ञवल्क्यः एवमेन श्रमं याति बीजगर्भसमुद्भवम्। याज्ञवल्क्योऽपि एतदेव उक्तवान्। एवं येनः शमं याति, येनः नाम पापं, पापं शमं याति बीजगर्भसमुद्भवम्। वैदिकं गार्भिकं यत् वर्तते तत् बीजेन गर्भेण समुद्भवं येनः शमं याति शान्तिं गच्छति इति याज्ञवल्क्योऽपि उक्तवान् इति संस्कारपरिभाषा निरूपणं भवति। अनन्तरं पुनः संस्कारपरिभाषा हि सम्यगेवं निरूपिता। गर्भाधानाख्य संस्कारः कालस्तोत्र निरूप्यते। एतावत्पर्यन्तं संस्कारस्य या परिभाषा वर्तते तदेव उक्तम् अस्माभिः। उत्तर गर्भाधानसंस्कारो नाम कः इत्येतादिकं नैव निरूपितम्। इतः परं तदुच्यते। तदर्थम् आरम्भे गर्भाधानसंस्कारस्य कः कालः इति कालस्तु उच्यते इति आरम्भः कृतः। हरये नमः।